ओम श्री गुरुभ्यो नमः। हरि ओम। प्राक्कालेन आप्तत्वस्य किं निर्वचनमिति अस्माभिः दृष्टं मीमांसकमतानुरोधेन। अनन्तरं तत्र हेतुज्ञानं च कथं भवति इत्यादिकमपि दृष्टम्। इदानीम् अन्ते अतश्च तेन इष्टसाधनत्वाद्यनुमितिः लोकवदेव नानुपपन्ना इत्येवं। यथा लौकिकस्थले चैत्रः पचेदित्यादिषु स्थलेषु यथा इष्टसाधनत्वाद्यनुमितिः तद्वद् वैदिकस्थलेऽपि यजेत स्वर्गकामः इत्यादिवाक्यात् पूर्वोक्त हेतुज्ञानं व्याप्तिज्ञानादिकमस्ति इति कृत्वा इष्टसाधनत्व अनुमितिः सम्भवति। यागः मदिष्टसाधनम् अयमत्र प्रवर्ततामित्याकारक प्रतरणाद्यजन्यहिताहितोपदेशजनक निष्ठ व्यापार विषयीभूत कृतिविषयत्वात् इत्येवं रीत्या तत्र अनुमानं सम्भवति इति उक्तम्। इदानीं पुनः विचारः। अनुमितौ तत्र यागे इष्टसाधनत्वं भासते। यागस्य इष्टसाधनत्वम् अस्ति इत्यवगम्यते अनुमितौ। इदानीं काचन शङ्का अत्र एवम् उद्भाव्यमाना अस्ति। यागस्य इष्टसाधनत्वं वस्तुतः अस्ति वा अथवा तद् भ्रमात्मकं ज्ञानं वा इत्येवं। वस्तुतः अस्ति न वा इत्येवं विचारः। न च भ्रमप्रमासाधारण्येन इष्टसाधनत्वाद्यनुमितेरेव प्रवृत्तिप्रयोजकत्वात् न भवन्मते यागादावपि इष्टसाधनत्वादिसिद्धिः इत्येवम्। अनुमितिः तादृश इष्टसाधनत्वाद्यनुमितिः अनुमितिः त्रिपलक्षणम् इष्टसाधनत्वज्ञानमिति स्वीक्रियत। इष्टसाधनत्वज्ञानं भ्रमप्रमसाधारण्येन यदिष्टसाधनताज्ञानं तत् प्रवृत्तिं प्रति कारणं भवति। अत्र अनुमितिः इति लिखितमस्ति इति कृत्वा प्रयोजकत्वम् इत्युक्तम्। एवं स्वीकर्तुं शक्यते। कदाचित् तत्र भ्रमः अस्ति। कः भ्रमः? एतद्यद् गमनमस्ति तत्र काशीं प्रति गन्तुम् उद्युक्ताः चत्वरः प्राप्तः। तत्र मार्गचतुष्टयमस्ति। एकेन मार्गेण एते आगतवन्तः इति कृत्वा अयं मार्गस्तु न इति ज्ञायते। इतोपि मार्गत्रयमस्ति। पुनः अस्माभिः केन मार्गेण गन्तव्यम् इति इदानीं संशयः जातः। कथञ्चित् तत्र दृष्टं तत्र अवधारणं न जातं। तत्रैव समीपे एषत् किं जातं गत्वा दृष्टं तत्र ईषत् फलकमस्ति। फलकम् ईषदन्यथा तत्र निर्दिष्टमासीत्। परन्तु तत् फलकं ईषद् नष्टावस्थायां वर्तते, नश्यमानमस्ति। अतः तत् सम्यक् न दर्शयति। तद्दृष्ट्वा एतेषाम् ईषद् भ्रमः जातः। अयमेव मार्गः काशीं प्रति गच्छति इति भ्रमः जातः। तर्हि तत्र इष्टसाधनताज्ञानम् अयं मार्गः काशीं प्रति गच्छति इत्येवम् इष्टसाधनताज्ञानं जातं। ते गच्छन्ति। तर्हि भ्रमात्मक इष्टसाधनताज्ञानेनापि पुरुषाणां किं दृष्टा? प्रवृत्तिर्दृष्टा। वस्तुतः अयं मार्गः काशीं न गमयति, परन्तु तथा ते चिन्तयन्ति अयं मार्गः काशीं गच्छति इति चिन्तयन्ति इति कृत्वा ते प्रवृत्ताः, कर्मणि प्रवृत्ताः। अतः प्रवृत्तिं प्रति इष्टसाधनता प्रमा अपेक्षते इति निर्बन्धः नास्ति। इष्टसाधनतायाः भ्रमः अस्ति चेदपि किं वक्तुं शक्यते? तत्र प्रवृत्तिर्वक्तुं शक्यते इति। एवं बहुधा अनेकेषु कर्मसु अस्माकम् एवं भाति। आदौ इदं कर्म मम इष्टं साधयति इत्येवं वयं चिन्तयामः। परन्तु कालान्तरे ज्ञायते तस्य कर्मणः इष्टसाधकत्वं नास्ति इत्येवं कालान्तरे ज्ञायते। परन्तु प्रवृत्तिकाले तु तत् कर्म इष्टसाधनम् इति ज्ञात्वैव वयं प्रवर्तामहे इति स्थितिरस्ति। अतः नियमेन इष्टसाधनता
प्रमा अपेक्षते इति निर्बन्धः नास्ति। तर्हि वैदिकस्थलेपि अनुमित अनुमानम् इदानीं सम्पादितम्, अतः तत्रापि इष्टसाधनत्व अनुमितिर्या वर्तते सा भ्रमात्मिकापि भवितुमर्हति। प्रमा इत्येव निर्बन्धः नास्ति, भ्रमात्मिका भवति। तर्हि भ्रमात्मकज्ञानस्य वस्तुसाधकत्वं न भवति। इदं वस्तु एवमेव अस्ति इति सिद्धिः भ्रमात्मकज्ञानेन न भवति। यथा पुरतः रज्जुः अस्ति चेदपि सर्पः इति भ्रमः जातः, पुरतः अस्ति रज्जुरेव अस्ति, परन्तु ज्ञानं सर्पः इति ज्ञानं जातं चेत् तत्र पुनः अस्माकं सर्पस्य सत्तायाः तत्र किं न भविष्यति, वस्तुतन्त्रे निर्णयः न भवति। वस्तुतन्त्रे सर्पसत्ता तत्र अस्ति इति वक्तुं न शक्यते, यथा तद्वदत्रापि। यथा वा लोके बालकस्य प्रवृत्तिर्भवतु इति कृत्वा किञ्चिदन्यथापि निरूपणं क्रियते। वचायाः भक्षणेन तत्र एवमेवं सिद्ध्यति, भवतां सम्यक् भवति इत्येवं। कषायादि पाने तत्र बालकानां प्रवृत्तिर्न भवति इति कृत्वा एवं पीयते चेत् समीचीनबुद्धिरायाति, समीचीनं धनकनकादिकं लभ्यते इत्येवं किञ्चित् उक्त्वा माता किं कारयति, तस्य औषधादिपानं कारयति। अभिप्रायः कः तत्र? एवं किञ्चित् निरूप्यते चेत् जनानां तत्र प्रवृत्तिर्भवति इति दृष्टं, बालकानां प्रवृत्तिर्भवति इति दृष्टं। भवताम् अग्रे गत्वा एतदपेक्षते वा, तर्हि इदानीम् एतत् पिबतु इत्येवं रीत्या। तर्हि सः बालः तत्सर्वं न जानाति इति कृत्वा एवं क्रियते चेत् मम समीचीनं स्यात्, अग्रे गत्वा मम धनकनकादिकं लभ्यते, अग्रे गत्वा मम समीचीनविद्या भवति इत्येवं सर्वं विचिन्त्य तस्मिन् कर्मणि प्रवर्तते। तादृशकषायपानादौ प्रवर्तते, वचाभक्षणादौ प्रवर्तते। तर्हि तत्र ते तत् कृते कषायपानादिकं कृतं चेत् अग्रे गत्वा धनकनकादिकं लभ्यते इति नास्ति निर्बन्धः, परन्तु तत्काले बालकस्य तत्र प्रवृत्तिर्भवतु, औषधभक्षणे प्रवृत्तिर्भवतु इत्येतदर्थम् ईषत् अन्यथा निरूपणं कृत्वापि तत्र प्रवृत्तिः कार्यते इति स्थितिः। वस्तुतः तत्र इष्टसाधनत्वं नास्ति। तादृश औषधपाने धनकनकादिरूप प्राप्तिसम्पादकत्वरूपम् इष्टसाधनत्वं तन्नास्ति। अन्यद् भवतु, अन्यत् नाम किम् इति चेत् रोगनाशकत्वरूपम् इष्टसाधनत्वं भवतु, परन्तु इदानीं बालकानां कृते किम् उक्तम्, एतत् क्रियते चेत् भवताम् अग्रे समीचीनविद्या लभ्यते, अनन्तरं सम्यक् शक्तिरायाति इत्येवं रूपेण, अथवा यत् तस्य बालकस्य यद् अभिप्रेतम् अत्यन्तं तस्य यः अंशः अभिप्रेतः सः अंशः अनेन सिद्ध्यति इत्युक्त्वा यथा कार्यते, अनृतम् उक्त्वा कार्यते, तादृश अंशः तादृशांशजनकत्वं वस्तुतः अस्य औषधपानस्य नास्त्येव। परन्तु बालकः माता वदति इति कृत्वा तत् सत्यमिति विचिन्त्य इष्टसाधनता अस्मिन् अस्ति, एतादृश औषधपाने मम यदिष्टं तत् साधकत्वम् अस्ति इत्येवं विचिन्त्य तत् कार्यं करोति, पानादिकं करोति इति स्थितिः। तत्र तस्य कर्मणः तादृश इष्टसाधनत्वं वस्तुतः नास्ति। इष्टसाधनत्वं रोगादिशामकत्वम् अस्ति एव, परन्तु माता यम् अंशमुक्तवती तादृशांशसाधकत्वं तु नास्ति इत्येवमस्ति स्थितिः। अतः तत्र भ्रमात्मकज्ञानेनापि प्रवृत्तिर्दृष्टा, इष्टसाधनत्वभ्रमेणापि प्रवृत्तिर्दृष्टा। तर्हि एवं किमर्थं क्रियते मात्रा इति चेत् तत्र तस्मिन् कर्मणि तस्य प्रवृत्तिर्भवतु इत्येतदर्थं। यद् अवश्यम् अपेक्षते रोगे जाते किम् अपेक्षते इति चेत् भेषजपानम् अवश्यम् अपेक्षते, परन्तु तद् रुचिकरं नास्ति इति कृत्वा बालकः न पातुमिच्छति, यतोहि तद् रुचिकरं न भवति। भेषजपानं सामान्यतः
रुचिकरं न भवति इति कृत्वा तत् पातुं नेच्छति। अतः एवम् अन्यथा निरूपणं कृत्वा प्रवृत्तिः सम्पाद्यते मात्रा इत्येवं स्थितिः। तद्वत् वैदिकस्थलेपि सर्वेषां कर्मणां पापनाशकत्वं तु अस्ति इति चिन्तयामः। सर्वेषां कर्मणां पापनाशकत्वं तु अस्ति। किञ्चित् कर्म क्रियते चेत् तत्र ईषत् सुखं वा दुःखं वा किञ्चित् भवत्येव इत्येवं रीत्या पूर्वकृतस्य पाप्मनः नाशस्तु भवत्येव इति पापनाश इदं तु अस्माभिः केन अनुरोधेन अर्थतः अपि अस्माभिः ज्ञातुं शक्यते। किमिति चेत् अदृष्टं यत् पूर्वमुत्पन्नं तत् कार्य एतत् भोगादिना नश्यते। तर्हि किञ्चित् दुःखं वा तत्र किम् अनुष्ठानकाले च दुःखं वा सुखं वा किञ्चित् भवति चेत् पूर्वतनीयं यददृष्टमस्ति तन् नश्यति इत्येवं रीत्या। अतः पापनाशः अवश्यं भवति। अहं सिद्धान्तानुरोधेन न वदन्नस्मि, सामान्यतः अयं पूर्वपक्षः अस्ति किल। अतः तादृशपाप्मनः नाशः भवतु इत्येतदर्थं प्रवृत्तिः सम्पादनीया अस्ति वेदेन। अतः स्वर्गकामः एतत् कामः इत्यादिकम् उच्यते। वस्तुतः तत्र इष्टसाधनत्वं नास्ति। तादृश इष्टसाधनत्वं स्वर्गादिसाधकत्वं यागस्य मास्तु। स्वर्गादिसाधकत्वं विना एवं पुरुषाणां प्रवृत्तिः वेदेन सम्पाद्यते। किमर्थं तथा पुरुषाणां तत्र प्रवृत्तिर्भवतु, अन्यथा यावत्पर्यन्तं विशेषतः एवं निरूपणं न क्रियते अत्यन्तक्लिष्टे कर्मणि जनानां प्रवृत्तिर्न भवति। क्लिष्टे कर्मणि जनानां प्रवृत्तिर्न भवति इत्यस्य कः आशयः इति चेत् तत्र धूमादि भक्षणं कर्तव्यं, दक्षिणादानं देयं भवति, दक्षिणा देया भवति ऋतुजां कृते। तावन्तः ऋत्विजः एकत्र सङ्ग्राह्याः भवन्ति, अनेकं धनकनकादिकम् अपेक्षते, बह्व्यः गावः अपेक्षन्ते इत्येवं तत्र प्रतिदिनम् अनुष्ठानं कर्तव्यम् अग्निहोत्रादि। इदं तु श्रमसाध्यमस्ति। अतः जनानां स्वरसतः तत्र प्रवृत्तिर्भवति इति तु नैव अस्ति। एवं रूपेण ग्रामकामः इत्येवं किञ्चित् उच्यते चेत् जनानां तत्र प्रवृत्तिर्भवति इत्येवं जनानां तत्र प्रवृत्तिर्भवतु, तद्वारा जनानां पापनाशः अपि भवतु, परन्तु तादृशपदार्थसिद्ध्यति इति निर्बन्धः मास्तु इति। भ्रमप्रमासाधारण्येन इष्टसाधनत्वाद्यनुमितेः एव प्रवृत्तिप्रयोजकत्वात् तर्हि भ्रमः अपि कदाचित् स्यात्। तदनुरोधेन भवन्मते यागादावपि इष्टसाधनत्वादिसिद्धिः, न भवन्मते यागादावपि इष्टसाधनत्वसिद्धिः। वस्तुतन्त्रे यागे इष्टसाधनत्वमस्ति इति भवता साधयितुं न शक्यते। भ्रमः अस्ति चेत् वस्तुसाधकं तन्न भवति, साधकः न भवति। अतः पूर्वम् इदानीमेव उक्तं भूतले सर्पः रज्जुं दृष्ट्वा सर्पः अस्ति इत्युक्तं चेत् सर्पसाधिका प्रतीतिर्यन्न भवति, भ्रमस्य वस्तुसाधकत्वं नास्ति। तद्वद् यागे इष्टसाधनत्वं वस्तुतन्त्रे अस्ति इति न भवति। भवतां ज्ञानं तथा स्यात् इत्येवम्। अनुमितिस्तु सम्पादनीया, अनुमितिस्तु सम्पाद्यते। प्रवर्तना अस्ति चेत् अनुमितिः सम्पादनीया, अनुमितिद्वारा प्रवृत्तिः सम्पादनीया। तादृशप्रवृत्तिः भ्रमद्वाराप्युपपद्यते, अन्यथाप्युपपद्यते। तर्हि नियमेन प्रमा अस्ति, वस्तुतन्त्रे इष्टसाधनत्वमस्ति इत्यादिकं न सिद्ध्येत् इति शङ्का। तत्र उच्यते ज्ञानस्य अस्मन्मते स्वतः प्रमाणत्वेन दोषाद्यभावे प्रमात्वस्यैव सिद्धेः। स्वतः प्रामाण्यं स्वीक्रियते ज्ञानस्य, स्वतः प्रामाण्यम् अस्ति इति कृत्वा पुनः तत्र भ्रमशङ्का न उदेति। स्वतः प्रामाण्ये सति अपि कदाचित् दोषादिकमस्ति चेत् अप्रामाण्यमेव निश्चेतव्यं भवति लौकिकवाक्यादौ। प्रकृते च तथा दोषः कश्चन नोपलभ्यते पूर्वोक्तया रीत्या। अतः इयं प्रमा इत्येव तत्र दृढीकृतं भवति। स्वतः प्रामाण्यमस्त्येव, तत्र दोषज्ञानमपि अप्रामाण्यशङ्कायां दोषाद्यभावेन पुनः प्रमात्वमेव दृढीकृतं भवति इत्यतः ईषदपि तत्र दोषो नास्ति। तर्हि
कथं तत्र भ्रमत्वोन्नयनं कर्तुं शक्यते? नैव सम्भाव्यते। अतः अयं प्रमा इत्येव भवति। अतः यागस्य वस्तुतन्त्रेऽपि इष्टसाधनत्वम् अस्ति। यागस्य कारणत्वं निराबाधं। यथा कपालस्य घटकारणत्वम् अस्त्येव वस्तुतन्त्रेऽप्यस्ति, तद्वद् यागस्य इष्टसाधनत्वं वस्तुतन्त्रेऽप्यस्त्येव इत्यभिप्रायः। सल्लिङ्गकपरामर्शस्य भ्रान्त अनुमित्यजनकत्वात् इत्येवं। तत्र पुनः स्वतः प्रामाण्यम् अङ्गीकृत्य अयं विचारः साधितः। यैः स्वतः प्रामाण्यमेव न स्वीक्रियते तेषां कृते इदमुत्तरं सम्यक् न भाति। इदानीं बौद्धानां मते ज्ञानानां स्वतः प्रामाण्यं नास्ति, परतः प्रामाण्यं। नैयायिकाश्च तथा वदन्ति, ज्ञानं परतः प्रमाणमित्येवं। तयोः कृते यत् पूर्वम् अस्माभिः उत्तरमुक्तं, स्वतः प्रमाणत्वेन दोषाद्यभावे प्रमात्वस्यैव सिद्धेः इति इदम् वक्तुं न शक्यते। इदम् असम्भावितं भवति। किमर्थं? स्वतः प्रामाण्यमेव न स्वीक्रियते। स्वतः प्रामाण्यपक्षः अङ्गीक्रियते चेत् प्रमात्वं सिद्ध्यति इति वक्तुं शक्यते। मीमांसकानां कृते इदमुत्तरं वक्तुं शक्यते। नाम मीमांसकानामेव केषाञ्चित् तत्र एवम् अवान्तरशङ्का स्यात्, तर्हि तद्वारणम् अनेन कर्तुं शक्यते, अनेन उत्तरेण कर्तुं शक्यते। स्वतः प्रामाण्यमेव यैः न स्वीक्रियते, तत्र स्वतः प्रामाण्यं प्रथमतः संसाधनीयं स्यात्, तदुत्तरकाले अत्र प्रमात्वं साधनीयं स्यात्। अतः सुलभतया युक्त्यन्तरम् उच्यते नैयायिकानां बौद्धानां कृते सल्लिङ्गकपरामर्शस्य भ्रान्त अनुमित्यजनकत्वात्। अत्र वस्तुतः बौद्धानां मते अनुमितिः तथा सर्वैः न स्वीक्रियते, परन्तु एकदेशमते अनुमितिः स्वीक्रियते। तदपि अभेदे सति कार्यकारणभावे सति अनुमितिः भवति इत्येवं। तत्र कार्यकारणभाव नाम तथा अत्र हेतुसाध्ययोः तथा कार्यकारणरूप इदं नास्ति। कृतिः अत्र प्रविष्टा, सर्वापि कृतिः नाम हेतु कृतिः प्रविष्टा अस्ति, सर्वापि कृतिः किञ्चित् फलसाधिकी भूता भवति इत्येवम् उक्त्वा बौद्धानां मतेऽपि एतदनुमानं युज्यते इति वक्तव्यं। तथा सति इदं दूषणं घटते सल्लिङ्गकपरामर्शस्य भ्रान्त अनुमित्यजनकत्वाच्च। सल्लिङ्गकपरामर्शः अस्ति, लिङ्गम् अस्माभिः प्रदर्शितं, तत्र व्यभिचारः नास्ति। इष्टसाधनत्वाभावाधिकरणे प्रतारणाद्यजन्यहिताहितोपदेशजनकनिष्ठ निरुक्ताकारकव्यापारविषयीभूतकृतिविषयत्वरूप हेतुरस्ति इत्यादि नास्ति, व्यभिचारः नास्ति। अनन्तरं तत्र हेत्वसिद्धिः, अनन्तरं साध्यासिद्धिः, साध्य अप्रसिद्धिः इत्यादि कश्चन दोषः एव नास्ति। अनन्तरम् अन्यत् किञ्चित् सत्प्रतिपक्षहेत्वन्तरमुन्नीयते इत्यादिकमपि न भवति। हेत्वन्तरमपि तत्र वक्तुं न शक्यते इति कृत्वा विरोधः इत्यादिकं भावयितुं न शक्यते। बाधः इति एकः तद् अंशः, परन्तु तत्र सः अंशः अस्माभिः द्रष्टुं न शक्यते, यतोहि जनकत्वं नास्तीति भवता उन्नेतुं न शक्यते। यद्यपि तत्र यागं कृत्वापि फलं न लब्धमिति चेत् प्रतिबन्धकं किञ्चित् स्यात्। यागानुष्ठाने यथा उक्तं तथा न कृतं स्यात्, वैगुण्यमपि स्यात्। अतः सामग्र्यभावादेव वारयितुं शक्यते इति कृत्वा बाधः अपि तत्र न भवति इत्येवम्। अयं परामर्शः सल्लिङ्गकपरामर्शः अस्ति। लिङ्गे सत्त्वमस्ति, सत्त्वञ्च व्याप्तिः पक्षधर्मता। अयं हेतुः पक्षे अस्ति, पक्षधर्मता अस्ति, यागादौ पक्षे अस्ति। किञ्च हेतौ व्याप्तिरपि वर्तते, साध्यनिरूपितव्याप्तिरपि हेतौ अस्ति। अतः कस्मिंश्चिदप्यंशे अत्र दोषो नास्ति इति कृत्वा भ्रम अनुमितिजनकत्वं वक्तुं न शक्यते। अयं परामर्शः भ्रान्त अनुमितिं जनयति इत्यादि नास्ति अस्ति तत्। अतः स्वतः प्रामाण्यं युष्माभिः नाङ्गीक्रियते चेदपि अत्र यस्मादयं परामर्शः सल्लिङ्गकः अस्ति अस्मिन् स्थले, हेतु यद् अंशद्वयम् अपेक्षते, व्याप्तिः पक्षधर्मता, तदस्ति एव
इति कृत्वा अत्र भ्रमस्य अवकाशः एव नास्ति। जायमानायाः अनुमितेः भ्रमत्वं सम्भावयितुं न शक्यते। सल्लिङ्गकपरामर्शस्य भ्रान्त्यनुमितिजनकत्वमेव न भवति इत्येव। अतः एवं रीत्या वा तत्र अनुमितेः प्रमात्वं साधयितुं शक्यते इत्येव। ये हि स्वतः प्रामाण्यं न स्वीक्रियते तेषां मतानुरोधेन एवमपि वक्तुं शक्यते। अस्मिन् मते युक्तिद्वयमपि घटते। परमते तावत् सल्लिङ्गकपरामर्शस्य भ्रमात्मक अनुमितिजनकत्वं वक्तुं न शक्यते। अत्र तु सल्लिङ्गकपरामर्शः अस्ति तर्हि अनुमितिः भ्रमात्मिका इति वक्तुं न शक्यते। विषयसिद्धिस्तु भवत्येव इत्येवम्। तत्र यद्यपि विशेषतः मणिकृदुक्तरीत्या चिन्तयामश्चेत् बाधस्य असङ्कीर्णत्वप्रतिपादनार्थं व्यभिचार असिद्धिभ्याम् असङ्कीर्णत्वप्रतिपादनार्थम् एकं स्थलं प्रदर्शितं मणिकर्भिः। उत्पत्तिकालिकः घटः गन्धवान् पृथिवीत्वात् इति। उत्पत्तिकालिकः घटः गन्धवान् पृथिवीत्वात् इति। अत्र पृथिवीत्वेन रूपेण हेतुना गन्धः साध्यते। यत्र यत्र पृथिवीत्वं तत्र तत्र गन्धः अस्त्येव। अनन्तरं तादृशपृथिवीत्वम् उत्पत्तिकालिकघटेऽप्यस्त्येव। पृथिवीत्वं जातिः तद् उत्पत्तिकालेऽपि भवत्येव। अतः यत्र यत्र पृथिवीत्वं तत्र गन्धः अस्त्येव। तत्र सुन्दोपसुन्दन्यायेन घटे गन्धः एव नास्ति इत्यादिकं तन्मास्तु। सुन्दोपसुन्दन्यायः अत्र नानेयः। अतः व्याप्तिस्तु प्रसिद्ध्यति। व्याप्तिस्तु अस्त्येव। एवञ्च तर्हि व्याप्तिरस्ति तादृश हेतु व्याप्तिरस्ति गन्धनिरूपितव्याप्तिरस्ति पृथिवीत्वरूपहेतुः उत्पत्तिकालिके घटेऽपि वर्तते इत्येवमस्ति स्थितिः। अथवा इदमपि चिन्तयितुं शक्यते। उत्पत्तिकालिकः वायुः अनुष्णाशीतस्पर्शवान् वायुत्वात्। तत्र एवं सुन्दोपसुन्दन्यायस्य अवकाशः एव नास्ति। तथा पुनः अवान्तरविभागो नास्ति तत्र वायुस्पर्शस्थले। वायुत्वे अनुष्णाशीतस्पर्शव्याप्तिरस्ति। यत्र यत्र वायुत्वं तत्र विजातीय अनुष्णाशीतस्पर्शः अस्त्येव। अतः व्याप्तिरस्ति। अनन्तरं तादृशवायुत्वं जातिः उत्पत्तिकालिकवायुः इति कृत्वा पक्षधर्मताज्ञानमप्यस्ति इत्येव स्वीकर्तुं शक्यते। यदि घटस्थले सुन्दोपसुन्दन्यायेन गन्धः एव नोत्पद्यते इत्येवं मतमादाय कदाचित् गन्ध अत्यन्ताभावाधिकरणे तादृशघटे सुरभ्यसुरभिकपालविजवारब्धे घटे यदि पृथिवीत्वमस्ति इति कृत्वा व्यभिचारः आशङ्क्यते तर्हि वायुमादायापि अस्माभिर्वक्तुं शक्यते। परन्तु स्थलं किञ्चित् प्रसिद्ध्यति। असिद्धिव्यभिचाराभ्यमसङ्कीर्णं बाधस्थलं प्रसिद्ध्यति। तत्र परामर्शः कथं स्यात् इति चिन्त्यमाने एवं भवति। उत्पत्तिकालिकः वायुः तादृशविजातीय अनुष्णाशीतस्पर्शव्याप्य वायुत्वान् इत्येवं भवति। उत्पत्तिकालिकः अयं वायुपदार्थः विजातीय अनुष्णाशीतस्पर्शव्याप्य वायुत्वान् इति परामर्शः भवति। अयं सल्लिङ्गकपरामर्शः अस्ति। यतोहि क्वचिदपि तदभाववति तत्प्रकारकत्वं दर्शयितुं न शक्यते। उत्पत्तिकालिके वायौ किमस्ति? वायुत्वमस्त्येव। वायुत्वस्य उपरि या व्याप्तिः सापि वायुत्वे अस्ति एव। का व्याप्तिः? विजातीय अनुष्णाशीतस्पर्शनिरूपिता व्याप्तिः वायुत्वे अस्ति। अतः सर्वे ये अंशाः तत्र ज्ञाने भासन्ते परामर्शे भासन्ते तेषां सर्वेषां तत्र प्रकारवत्ता अस्ति एव। यो यः विशेष्यः तत्र वर्तते तत्र उक्तसम्बन्धेन प्रकारवत्वम् अस्ति एव। तर्हि अयमपि सल्लिङ्गकपरामर्शः जातः। अयं परामर्शः ईषदपि परामर्शे तदभाववति तत्प्रकारकत्वं दर्शयितुमेव न शक्यते। सर्वांशे तत्र प्रमा अस्ति। सर्वांशे प्रमा अस्ति चेदपि अग्रे जायमाना अनुमितिः कीदृशी अस्ति इति चेत्
उत्पत्तिकालिकः वायुः विजातीयस्पर्श अनुष्णाशीतस्पर्शवान् इत्येवं भवति। तस्याः अनुमितेः भ्रमत्वमस्ति। नाम सल्लिङ्गकपरामर्शस्य भ्रमानुमितिजनकत्वमपि मणिकृद्भिरेव असिद्धिव्यभिचार अभ्याम् असिद्धिव्यभिचारापेक्षया बाधः असङ्कीर्णः इति दर्शनकाले प्रदर्शितमस्ति। असङ्कीर्णं स्थलं तत्र बाधः एव वर्तते, असिद्धिरपि नास्ति, स्वरूपासिद्धि एतत् किं नास्ति, व्यभिचारोऽपि नास्ति इत्येवम् उक्तं। तर्हि असिद्धिः व्यभिचारः नास्ति चेत् परामर्शः प्रमात्मकः अनुमितिस्तावत् जायमान भ्रमात्मिका इत्येव तत्र अस्ति वस्तुतः स्थितिः। तर्हि सल्लिङ्गकपरामर्शः अस्ति, भ्रमात्मक अनुमितिरपि जायते इति दृश्यते। तर्हि भवद्भिः अत्र कथमेवं वक्तुं शक्यते सल्लिङ्गकपरामर्शेण भ्रमात्मिक अनुमितिर्न जायते इति कथं वक्तुं शक्यते इति प्रश्नः स्यात्। तत्र एवं वक्तव्यं। तर्हि इदं नैयायिकमते स्पष्टतया उत्तरं न दत्तं भवति किल, नैयायिकैरेव स्वीक्रियते इति चेत् यत् मणिकृद्भिः स्थलं स्वीकृतं यत् उत्पत्तिकालिकः वायुः इत्येवम्, अस्मिन् स्थले पक्षे विशेषणमेकं दत्तमस्ति। नियमेन असिद्धिव्यभिचार असङ्कीर्णबाधः यत्र भवति, असिद्धिः अपि नास्ति व्यभिचारोऽपि नास्ति, तद् असङ्कीर्णः बाधः यत्र भवति तत्र द्वेधा गतिर्वक्तव्या। एकं पक्षे देशस्य अवच्छेदकत्वम् अङ्गीकार्यम् अथवा कालस्य अवच्छेदकत्वम् अङ्गीकार्यम् इति। कालं वा देशं वा अवच्छेदकत्वेन स्वीकृत्य पक्षः तत्र निरूपणीयः भवति। यथा उत्पत्तिकालिकः वायुः विजातीयस्पर्शवान् वायुत्वादिति इति वा वक्तव्यम्। अथवा मूलावच्छिन्नः वृक्षः कपिसंयोगी एतद्वृक्षत्वात् इति वा वक्तव्यम्। तत्र एतद्वृक्षत्वे कपिसंयोगव्याप्तिरस्त्येव, एतद्वृक्षत्वं मूलावच्छिन्ने वृक्षेऽप्यस्त्येव। तर्हि मूलावच्छिन्नः वृक्षः तादृशकपिसंयोगव्याप्य वृक्ष एतद्वृक्षत्ववान् इत्येवं परामर्शः भवति। परामर्शः प्रमात्मकः, जायमानानुमितिः भ्रमात्मिका, मूलावच्छिन्नः वृक्षः कपिसंयोगवान् इत्येवम् अनुमितिः भ्रम। अतः नियमेन तत्र परामर्शे ईषदपि दोषो नास्ति इति स्थितिं सम्पाद्य अनुमितिः भ्रमात्मिका इति यदि वक्तव्यं भवति, तर्हि नियमेन तत्र पक्षे देशस्य वा कालस्य वा अवच्छेदकत्वम् अवश्यम् अङ्गीकार्यम्, अन्या गतिर्नास्ति। देशस्य कालस्य अवच्छेदकत्व अन्यतरस्य अवच्छेदकत्वे अङ्गीक्रियमाणे एव असङ्कीर्णः बाधः उपपादयितुं शक्यते। सल्लिङ्गकपरामर्शस्य भ्रान्ति अनुमितिजनकत्वं तस्मिन्नेव स्थले सम्भाव्यते। किञ्च साध्यमपि कथमपेक्षते इति चेत् अव्याप्यवृत्तिसाध्यं तत्र अपेक्षते, अन्यथा वक्तुमेव न शक्यते। यथा इदानीं सत्तावान् जातेः इति स्वीक्रियतां व्याप्यवृत्तिस्थलं, पक्षः उत्पत्तिकालावच्छिन्नः घटः अथवा मूलावच्छिन्नः वृक्षः इति भवद्भिः पक्षे देशस्य वा कालस्य वा अवच्छेदकत्वं स्वीक्रियते चेदपि तत्र जायमानानुमितिः किं न भवति, भ्रमात्मिका न भवति। किमर्थं, साध्यं कीदृशमस्ति इति चेत् साध्यं व्याप्यवृत्ति अस्ति सत्ता इति। अतः उत्पत्तिकालिकः घटः सत्तावान् जातेः भ्रमः नास्ति, मूलावच्छिन्नः वृक्षः सत्तावान् जातेः भ्रमः नास्ति। नाम भ्रमः नास्ति नाम बाधः न भवति, बाधो न भवति इति वक्तव्यमासीत् मया। बाधो न भवति, उभयत्रापि बाधो न भवति। नाम पक्षे विशेषणं दत्तं, परन्तु साध्यं व्याप्यवृत्ति अस्ति चेदपि किं न भवति, असङ्कीर्णः बाधः तत्र निरूपयितुं न शक्यते। तर्हि असङ्कीर्णे बाधे निरूपणीये नियमेन अस्माभिः किं द्रष्टव्यं, द्वयमपेक्षते। साध्यं कीदृशमपेक्षते, अव्याप्यवृत्तिः अपेक्षते। पक्षे देशस्य वा कालस्य वा अवच्छेदकत्वम् अवश्यमपेक्षते इत्यंशद्वयं यद्यस्ति
तर्हि बाधस्य असङ्कीर्णत्वं प्रतिपादयितुं शक्यते। नाम सल्लिङ्गकपरामर्शस्य भ्रान्त्यनुमितिजनकत्वं तस्मिन्नेव स्थले वक्तुं शक्यते इति। पुनः वदामि, सल्लिङ्गकपरामर्शः भ्रमात्मिकाम् अनुमितिं कदा जनयितुं प्रभवति इति चेत् स्थितिविशेषे। का सा स्थितिः इति चेत् साध्यम् अव्याप्यवृत्ति अपेक्षते। एवञ्च पक्षः नियमेन देशेन वा कालेन वा अवच्छिन्नः अपेक्षते। तत्काले एव तत्रापि विशेषतः यत् साध्यमुपात्तम् अव्याप्यवृत्तिसाध्यं यदुपात्तं तद् अनवच्छेदकदेशः पक्षस्य अवच्छेदकः अपेक्षते, अथवा अव्याप्यवृत्ति यत् साध्यं तद् अनवच्छेदकः कालः पक्षस्य अवच्छेदकः भवति इत्येवं स्थितिः। साध्य अनवच्छेदक देशकाल अन्यतर अवच्छिन्नः पक्षः। ज्ञातं, साध्येन अनवच्छिन्नः यः देशः यश्च वा कालः तदन्यतरेण अवच्छिन्नः पक्षः अपेक्षते। अनन्तरं साध्यम् अव्याप्यवृत्ति अपेक्षते। एकेन वाक्येन वक्तव्यं चेत् अव्याप्यवृत्तिसाध्य अनवच्छेदक देशकाल अन्यतर अवच्छिन्नः पक्षः यदि भवति तस्मिन् काले असङ्कीर्णं बाधं वयं प्रदर्शयितुं प्रभवामः इति स्थितिः। प्रकृतस्थलेपि यत् मया पूर्वमुक्तं वायुः तादृश उत्पत्तिकालिकः वायुः स्पर्श विजातीय अनुष्णाशीतस्पर्शवान् वायुत्वादिति। अयं यः विजातीय अनुष्णाशीतस्पर्शः सः कालिक अव्याप्यवृत्तिरस्ति। उत्पत्तिक्षणे सः नास्ति, द्वितीयादिषु क्षणेषु सः वर्तते इति कालिक अव्याप्यवृत्तित्वम् आगतम्। स्वाभावसामानाधिकरण्यमस्ति। स्वं तादृश विजातीय अनुष्णाशीतस्पर्शः स्वाभावः प्रथमक्षणे वर्तते, तत् सामानाधिकरण्यं तादृश द्वितीयक्षणावच्छेदेन वर्तते। नाम द्वितीयक्षणावच्छेदेन नाम तस्मिन्नेव घटे प्रथमक्षणे अभावः अस्ति घटेन वायु, तस्मिन्नेव वायु प्रथमक्षणे स्पर्शाभावः अस्ति, द्वितीयादिषु क्षणेषु हेतदस्ति इति कृत्वा किमस्ति स्पर्शः अस्ति इति कृत्वा सामानाधिकरण्यं वायुमादाय सामानाधिकरण्यम् अस्ति। दैशिकं सामानाधिकरण्यम् अस्ति, एकस्मिन्नेव देशे वर्तते। एवम् अत्र अतः अयम् अव्याप्यवृत्तिः अस्ति स्पर्शः। द्वितीयमुक्तं मूलावच्छिन्नः वृक्षः कपिसंयोगी एतद्वृक्षत्वादिति। अस्मिन्नपि स्थले कपिसंयोगः यत् साध्यम् अव्याप्यवृत्तिरस्ति, इदं तु बहु प्रसिद्धम्। एकस्मिन्नेव वृक्षे संयोगोऽपि वर्तते, संयोगाभावोऽपि वर्तते। अतः साध्यम् अव्याप्यवृत्तिः अस्ति। साध्यस्य अवच्छेदकः यः देशः कालः वा अनुष्णाशीतस्पर्शस्य अवच्छेदकः अनवच्छेदकः क्षन्तव्यं साध्यस्य अनवच्छेदकः देशः कालः, अनुष्णाशीतस्पर्शस्य अनवच्छेदकः कालः उत्पत्तिकालः, संयोगस्य अनवच्छेदकदेशः मूलदेशः। तदवच्छिन्नः एव अत्र पक्षः अस्ति। तादृश उत्पत्तिकालिकः वायुः, मूलावच्छिन्नः वृक्षः इत्येवम्। अतः अव्याप्यवृत्तिसाध्य अनवच्छेदक देशकाल अन्यतर अवच्छिन्नः पक्षः तत्र वर्तते। अतः तत्र सल्लिङ्गकपरामर्शेण अपि भ्रमात्मिक अनुमितिर्जाता इति। अयमंशः अत्यन्तं स्पष्टः। तादृशी स्थितिरत्र नास्ति इति उच्यते जातम्। इदं यत् पूज्यपादैः यः हेतुरुक्तः सल्लिङ्गकपरामर्शस्य भ्रान्तानुमिति अजनकत्वादिति, सः इदानीम् उपपद्यते। किमर्थम्? अस्माकं स्थलं कीदृशमस्ति इति चेत् यागः इष्टसाधनम् अयमत्र प्रवर्ततामित्याकारक आप्तेच्छा अस्तु प्रतारणाद्यजन्य हिताहितोपदेशजनकनिष्ठ अयमत्र प्रवर्ततामित्याकारक व्यापारविषयीभूतकृतिविषयत्वात् इत्येवं स्थलमस्ति। अस्मिन् स्थले यागः पक्षः अस्ति, तत्तत् कर्म पक्षः भवति। तत्र किं नास्ति, अवच्छेदः एव अस्माभिः केनचित् देशेन वा कालेन वा अवच्छिन्नः पक्षः अस्माभिर्नैव स्वीकृतः। यागत्वेन यागः अत्र पक्षः। किञ्च साध्यं कीदृशमस्ति इति चेत् कीदृशं तादृश भ्रमात्मकपरामर्शेण भ्रमात्मिक अनुमितिः यत्र भवति तत्र साध्यम् अव्याप्यवृत्तिः अस्ति, परन्तु अत्र तथा नास्ति। यागे यत् स्वर्गसाधनत्वम् अस्माभिरनुमीयते
इष्टसाधनत्वं स्वर्गसाधनत्वं स्वर्गसाधनत्वम् इत्यनुमीयते तद् सर्वदा अस्ति एव स्वर्गसाधनत्वं कस्मिंश्चित् देशे भवति कस्मिंश्चित् देशे न भवति कस्मिंश्चित् काले भवति कस्मिंश्चित् काले न भवति इत्यादिकं नास्ति अतः किञ्चित् देशावच्छेदेन स्व इष्टसाधनत्वं किञ्चित् देशावच्छेदेन इष्टसाधनत्वं नास्ति किञ्चित् कालावच्छेदेन इष्टसाधनत्वं किञ्चित् कालावच्छेदेन इष्टसाधनत्वं नास्ति इति आदि वक्तुं न शक्यते यथा कपालस्य घटकारणत्वं किञ्चित् देशकाल अवच्छिन्नं न भवति यत्र क्वचित् भवन्तः सामग्रीं सम्पादयन्ति तत्र घटेन कपालः कर्तुं शक्यते कालो वा देशो वा तत्र तथा इदं नास्ति सामग्री अस्ति चेत् भवति तद्वत् अत्रापि यद्यपि तत्र आर्यावर्तातिरिक्ते देशे कृतमपि कर्म फलजनकं न भवति इत्युच्यते आर्यावर्त अतिरिक्तदेशेपि कृतमपि कर्म फलजनकं न भवति तेन देशविशेषावच्छेदेनैव इष्टसाधनत्वम् इत्युक्तं भवति देशविशेषावच्छेदेनैव इष्टसाधनत्वं नाम आर्यावर्त भिन्नदेशावच्छिन्नः यागः इत्येवं किञ्चित् उच्यते चेत् तत्र किं भविष्यति शमः भवेत् नाम कथं भवति आर्यावर्त भिन्नदेश काले तु श्रमः नास्ति यतोहि तत्र कालनिर्बन्धः नास्ति तत्रापि विशेषतः उच्यते कलियुगे 5,000 वर्षादनन्तरम् अग्निहोत्रादिकं न कर्तव्यम् इत्येवं रीत्या उच्यते परन्तु फलजनकत्वांशे अन्यथा निरूपणं न तदुत्तरकाले क्रियते चेत् फलं न लभ्यते इत्यादि किञ्चित् कालानुरोधेन नास्ति मया तु न ज्ञायते देशानुरोधेन तु अस्ति यस्मिन् देशे कृष्णमृगः स्वरसतश्चरति सः यागयोग्यः देशः तद्भिन्ने देशे यागः क्रियते चेत् फलं न भवति इति निरूप्यते सामान्यतः तर्हि तदनुरोधेन चिन्तयामश्चेत् अत्रापि कदाचित् किं स्यात् पक्षः ईषदन्यथा निरूपयितुं शक्यते नाम कथं भवति पूर्वोक्तस्थितिरेव अस्माभिः सम्पादयितुं शक्यते पूर्वोक्तस्थितिः इत्यस्य कः अभिप्रायः साध्यम् अव्याप्यवृत्ति इष्टसाधनत्वम् अव्याप्यवृत्ति दैशिक अव्याप्यवृत्ति जातं कथम् आर्यावर्तदेशीययागे इष्टसाधनत्वं वक्तुं शक्यते आर्यावर्तभिन्नदेशीययागे इष्टसाधनत्वं वक्तुं न शक्यते इत्येवं भिन्नः देशः इति इदानीम् एवं तत्र अन्यः यः आफ्रिका इत्यादि देशः वर्तते तत्र गत्वा यागः क्रियते चेत् तथा विशेषतः फलं नास्ति इत्येव अतः अयम् अव्याप्यवृत्तिः जातः साध्यम् अव्याप्यवृत्तिः अस्ति इष्टसाधनत्वं किञ्चित् देशावच्छेदेन वर्तते किञ्चित् देशावच्छेदेन नास्ति तदुत्तरकाले पुनः पक्षः तादृश अव्याप्यवृत्ति यत् साध्यं तदनवच्छेदकः यः देशः आफ्रिकादिदेशः अमेरिकादिदेशः तदवच्छिन्नः पक्षः नाम कथं वक्तव्यम् अमेरिकादेशावच्छेदेन क्रियमाणः यागः अमेरिकादेशावच्छेदेन क्रियमाणः यागः इष्टसाधनत्वव्याप्य तादृशहेतुमान् इत्येवं वक्तव्यम् इष्टसाधनत्वव्याप्य तादृशहेतुमान् अयम् इदानीं परामर्शः सल्लिङ्गकपरामर्शः अस्ति यतोहि यागे तादृश अमेरिकदेशावच्छिन्ने यागे किं वर्तते अयमत्र प्रवर्ततामित्यादि हेतुरस्ति इति कृत्वा तत्र असिद्धिर्नास्ति हेतु इष्टसाधनत्वव्याप्तिरस्ति इति कृत्वा किं नास्ति व्यभिचारादिकमपि नास्ति अयं सद्धेतुक सल्लिङ्गकपरामर्शः अस्ति जायमान अनुमितिः कीदृशी अमेरिकदेशावच्छिन्नः यागः इष्टसाधनतावान् इत्येवम् अनुमितिः भ्रमात्मिका भवितुमर्हति तर्हि कथं सल्लिङ्गकपरामर्शस्य भ्रान्तानुमित्ति अजनकत्वम् इति उच्यते तत्र भ्रान्तानुमिति जनकत्वं वक्तुं शक्यते मणिकारेण यादृशं स्वीकृतं तादृशमपि वक्तुं शक्यते किल एवं तत्र अयम् अभिप्रायः अयमत्र प्रवर्ततामित्याकारक आप्तेच्छा इत्यस्मिन् स्थले देशः अपि तत्र निवेशनीयः अस्ति अयम् अस्मिन् कर्मणि एतद्देशे प्रवर्ततामित्येवं हेतौ देशं निवेश्य इदं
यथा आप्तत्वादिकं प्रमाणान्तरेण ज्ञायते तद्वत् अत्रापि तथा कव्यं भवति। प्रमाणान्तरेण अवधारिते प्रमाणान्तरेण यादृशदेशः अपेक्षते तादृशदेशे प्रवर्ततामित्येवं। तादृश व्यापार नाम अपूर्व यः कल्पितः लिङ्गे कल्पितः यः लिङ्गेन लिङ्पदे कल्पितः यः अपूर्वधर्मः अस्ति, अलौकिकः धर्मः अस्ति। अपूर्वधर्मः नाम प्रमाणान्तरेण अज्ञायमानः एतद्वशादेव गृह्यमाणः इत्यभिप्रायेण अपूर्वधर्मः इत्युक्तम्। अलौकिकः धर्मः यः अस्ति तादृशधर्मस्य विषयः देशोऽपि तत्र ग्राह्यः भवति। अयं पुरुषः एतदार्यावर्तदेशावच्छेदेन अस्मिन् कर्मणि प्रवर्तताम्। अत्र किं प्रमाणम्? आर्यावर्तदेशे प्रवर्ततामिति विधिः तं देशमपि विषयीकरोति इति चेत् अस्ति, मनुना तथा उक्तमस्ति। यतोहि तत्र यस्मिन् देशे मृगः कृष्णश्चरति सः देशः यागयोग्यः न त्वन्यः इत्येवं विशेषतः तत्र निर्बन्धः स्मृतिकारैः कृतः अस्ति। तदनुरोधेन तादृश अपूर्वे अयमंशः मीमांसकैः साधितः एव अस्ति। कौस्तुभे अयमंशः उक्तः। यद्यपि वेदे तथा उपलब्धिर्नास्ति, वेदः सामान्यतः वदति स्वर्गकामो यजेत इति, तथापि स्मृत्यनुरोधेन तस्य आर्यावर्तदेश अवच्छेदेन, आर्यावर्तनम् एवं भरतभूमिः भरतखण्डे अनुष्ठीय अनुष्ठान एव फल नान्यथा इति स्मृत्या सङ्कोचः इष्यते। यद्यपि स्वर्गकामः इति श्रुतं चेदपि अस्माभिः युक्त्या आहिताग्नीनामेव अधिकारः इति निश्चीयते। तत्रापि अध्ययन सम्पन्नाः आहिताग्नयः सामर्थ्यवन्तः एतेषामेव इत्येतत् त्रितयं यस्य वर्तते स एव तत्र अधिकारी इति यथा निश्चीयते। वेदः न वदति चतुर्थवर्णीयस्य मास्तु इति न वदति, परन्तु अत्र युक्त्या तु यथा निश्चीयते वेदस्य सङ्कोचः भवति, स्वर्गकामः इत्यादीनां सङ्कोचः यथा भवति तद्वत् अत्रापि सङ्कोचः इष्यते इति मीमांसकैरङ्गीकृतमेव अस्ति। इदं तु नूतनतया नोच्यते मया। अतः तादृशस्मृतेः स्मृत्युक्तम् अंशम् अपि योजयित्वा यदि हेतुं निवेशयामः, हेतुः कीदृशः भवति? अयं तादृश भरतखण्डदेशावच्छेदेन अस्मिन् कर्मणि प्रवर्ततामित्याकारक आप्तनिष्ठ इच्छा इत्येवं। तर्हि भरतखण्डदेशावच्छेदेन अस्मिन् कर्मणि प्रवर्ततामिति यदि आप्तस्य इच्छा, तादृश आप्तेच्छविषयीभूतकृतिविषयत्वम् अमेरिकदेशावच्छिन्ने यागे नास्ति इति अस्माभिः किं वक्तुं शक्यते? अयं परामर्शः भ्रमः इति वक्तुं शक्यते। यतोहि हेतुः साध्ये नास्ति, हेतुः पक्षे नास्ति, क्षन्तव्यः साध्ये नास्ति। भवद्भिः पक्षः कः स्वीकृतः इति चेत् अमेरिकदेशावच्छिन्नः यागः इत्येवं पक्षः स्वीकृतः। अस्माभिरिदानीं हेतुः अलौकिकधर्मशयः प्रविष्टः अस्ति, शब्दभावना। तत्र मन्वाद्युक्त अंशः अपि योज्यते चेत् भरतखण्डदेशावच्छेदेन यागानुष्ठाने प्रवर्ततामित्याकारः यदि प्रदर्श्यते चेत् तादृशहेतुः तस्मिन् यागे बाधितः, हेतुः बाधितः नाम हेतुः नास्ति इति स्वरूपासिद्धिः। मीमांसाभाष्यायां हेतुः पक्षे असिद्धः इति दोषो वा भवति इति कृत्वा अयं परामर्शः सल्लिङ्गकः एव नास्ति इत्यस्माभिर्वक्तुं शक्यते। परामर्शः सल्लिङ्गको नास्ति इत्येवम्। अतः कथञ्चिदपि मणिकृत उक्तरीत्या नाम असङ्कीर्णपादस्थले तैः उक्तरीत्या सल्लिङ्गकपरामर्शस्य यद्यपि भ्रान्तानुमितिजनकत्वं स्यादपि, परन्तु तत्रत्या स्थितिरत्र नास्ति। तत्र कीदृशी स्थितिरपेक्षते? अव्याप्यवृत्तिसाध्य अनवच्छेदक देशकाल अन्यतर अवच्छिन्नः पक्षः अपेक्षते, तथा तु अत्र न भवति इति। सा स्थितिरत्र नास्ति इति कृत्वा तादृशस्थित्यभावे तत्र परामर्शस्य सल्लिङ्गकपरामर्शस्य प्रमात्मक अनुमितिजनकत्वमेव भवति। यदि कथञ्चित् हठात् अमेरिकदेशावच्छिन्नः यागः पक्षः, तत्र अस्माभिः इष्टसाधनत्वं साध्यते, तथा सति बाधः भवति किल। पुनः सल्लिङ्गकपरामर्शस्य भ्रान्तानुमितिजनकत्वम् आपद्यते, इष्टसाधनत्वं तत्र वस्तुतः नास्ति इत्येवं चेत् तत्र उच्यते हेतुः अपि तादृशमन्वादिवचनानुरोधेन
भरतखण्डावच्छिन्नत्वं निवेशनीयं कर्मणि। तर्हि तादृशः भरतखण्डावच्छिन्नः यागः विषयः अस्ति, तादृशहेतुविषयः अस्ति, तादृशः विशिष्टः हेतुः अमेरिकदेशावच्छिन्ने यागे पक्षे नास्ति इति कृत्वा तत्र हेतुः पक्षे नास्ति इत्यादाय एव परामर्शस्य भ्रमत्वं सम्पादयितुं शक्यते इति अनुपपत्तिः न काचन वर्तते। अतः अन्ततो गत्वा अत्र इष्टसाधनत्वानुमितिः भ्रमात्मिका न भवति इति अंशः साधनीयः तावदेव। अतः सिद्धं शक्यतावच्छेदकस्य अतिप्रसक्तत्वेपि लोके वेदे वा विशेषलाभः निरुक्तसंसर्गलाभश्च। शक्यतावच्छेदकम् अतिप्रसक्तं व्यापारत्वं तद् धात्वर्थेऽप्यस्ति, अन्यत्र बहुत्र अस्ति व्यापारत्वं वक्तुं शक्यते, तथापि बहुत्र अतिप्रसक्तश्चेदपि लोके वा वेदे वा विशेषलाभः व्यापारविशेषः इच्छारूपः, लोके इच्छारूपः इच्छाविशेषः प्रवर्तनारूप इच्छा, वेदेपि तथा प्रवर्तनरूप अलौकिकः धर्मः इत्येवम् अतिप्रसक्तस्यापि शक्यतावच्छेदकस्य अतिप्रसक्तिरस्ति चेदपि शक्यस्य विशेषलाभः अस्माभिः सम्पादयितुं शक्यते, निरुक्तसंसर्गलाभश्च। तादृशः यः संसर्गः स्वविषयकज्ञानविशेषजन्य अनुमितिप्रयोज्यत्वरूपसंसर्गः, तादृशसंसर्गोऽपि अस्माभिः संसर्गविशेषोऽपि सम्पादयितुं शक्यते इत्येवं द्वयमपि अस्माभिः सम्पादयितुं शक्यते। अतः शक्यतावच्छेदकस्य अतिप्रसक्तत्वमस्ति इति कृत्वा आपादनं न कर्तव्यं, विशेषलाभस्तु अस्माभिः प्रमाणान्तरेणापि सम्पादयितुं शक्यते इत्यंशः अस्माभिर्दृष्टः। तदुत्तरकाले व्याख्यानम् अग्रिमकक्षायां भवतु। नमस्कारः।